एवं प्राप्ते अभिधीयते अंतर्यामी अधिदेव अधिलोकादिषु तद्धर्म व्यपदेशात् अंतर्यामी परमात्मा कुतः अधिदैव अधिलोकादिषु इति तत्र अंतर्यामी ब्राह्मणे इत्यधिदैवम् इति अधिलोकम् इत्यस्ति। तदेव अत्र उच्यते अधिदैव अधिलोक इत्यत्र व्याख्यानं अधिदैव अधिलोकादि पदचिह्नितेषु इति भगवता अधिदैव अधिलोकादि पदचिह्नितेषु वाक्येषु श्रूयमाणः इति। तत्र अंतर्यामी अधिदैव अधिलोकादिषु इति सूत्रपाठः वर्तते। अधिदैव अधिलोकादिषु इति सूत्रपाठः वर्तते। एवं सूत्रपाठः अपेक्षितः अधिदैवम् अधिलोकम् इति। तथा सूत्रपाठः नास्ति। दैवलोकादिषु इति अस्ति चेदपि चिंता नास्ति। यतः अधिदैवम् इति अध्युपसृष्ट दैव शब्दस्य सप्तम्यर्थघटितः अर्थः। दैववृत्ति अनन्तरं लोकवृत्ति इत्यर्थः भविष्यति। तथापि सूत्रेण उक्तम् अधिदैव अधिलोकादिषु इत्युक्तम्। तेन किम् आयाति अधिदैवे अधिलोके इति आगच्छति। तथा युक्तम् अधिदैवम् इति स्यात् अधिलोकम् इति स्यात् अथवा दैवलोकादिषु इति स्यात्। अतः भगवता एवं व्याख्यातं कृतम् इदं वाक्यपरम् शब्दपरम् अधिदैव अधिलोकादि पदचिह्नितेषु इति शब्दप्रतया भगवता व्याख्यानं कृतम्। ज्ञायते वा कुतः श्लोककाशिकाय एवं व्याख्यानं कृतमिति ज्ञातुं किल। तत्र श्रूयमाणः तादृशपदचिह्नितेषु वाक्येषु श्रूयमाणः अंतर्यामी अपहतपाप्मा परमात्मा नारायणः। तत्र अंतर्यामी अपहतपाप्मा इत्यस्ति। अंतर्यामी अथ च अमृतः इति अपहतपाप्मत्वमपि उक्तमस्ति। अंतर्यामित्वेन अपहतपाप्मत्वेन च श्रूयमाणः परमात्मा नारायणः। तत्र काण्डपाठे माध्यन्दिनपाठे च भेदः वर्तते। काण्डपाठसिद्धेभ्यः अधिदेवादिमभ्यः अधिदेवादिमभ्यः न अधिदेव इति शब्दयुक्तेभ्यः वाक्येभ्यः अधिलोक अधिकानि अधिलोकादिमन्ति वाक्यानि माध्यन्दिनपाठे सन्ति इति ज्ञापनार्थं तत्र अधिदैव अधिलोकादिषु इति उभयोः उपादानम् इति। तत्र अधिदैव इत्येव उच्यताम्। अधिदैव अधिलोकादिषु इति कुतः उक्तम् इति चेत् तत्र अधिलोक इति पर्यायः माध्यन्दिनपाठे श्रूयते। अतः माध्यन्दिनपाठस्य काण्डपाठस्य च विषयभेदः इति कश्चित् सन्देहः भविष्यति। तथा नास्ति। उभयसाधारणतया बहवः पर्यायाः सन्ति। ईषत् तत्र पर्यायभेदाः सन्ति चेदपि तत्र एकविषयत्वप्रत्यभिज्ञानं बहु प्रकारेण अत्र भवति। एकविषयत्व प्रत्यभिज्ञापकानि बहूनि लिङ्गानि सन्ति। अतः ईषत् तत्र भेदः पर्यायेषु अस्ति चेदपि उभयोः एकविषयकत्वमेव शाखयोः
इति अत्र अभिप्रायः। अनुक्तम् अन्यतो ग्राह्यम् इति न्यायः अत्र आश्रयणीयः इति श्रुतप्रकाशितः। तदेव उभयेष्वपि वाक्येषु अन्तर्यामी परमात्मा इत्यर्थः। उभयेष्वपि वाक्येषु अन्तर्यामी परमात्मा इत्युक्तौ उभयेष्वपि वाक्येषु श्रूयमाणः अन्तर्यामी परमात्मा इति अर्थः। कुतः? तद्धर्मव्यपदेशात्। इदानीं पूर्वपक्षस्य समाधानम् उच्यते। परमात्मधर्मः भवति यत् एक एव सन् सर्वलोक सर्वभूत सर्वदेवादीन् नियमयति इति। पूर्वपक्षिणा उक्तम् एतत् सर्वं जीवेष्वपि अन्वेति। कथम् अन्वेति इति जीवेन कथम् अन्वेति इति पृष्टे जीवबहुत्वमादाय अन्तर्यामी जीवबहुत्वस्य सत्त्वात् अन्तर्यामी बहुत्वम् आश्रित्य वाक्यसमन्वयः कर्तुं शक्यते इति तैः उक्तम्। तत् मनसि निधाय भाष्यकारेण भणितं यत् एक एव सन् सर्वलोक सर्वभूत सर्वदेवादीन् नियमयति इति। तत्र व्यक्तिभेदः न निर्दिष्टः किल इति। तत्र प्रतिपर्यायं यच्छब्दस्य आवृत्तिः कृता वर्तते, अतः अन्तर्यामी बहुत्वं ज्ञायते इति पूर्वपक्षिणः अभिप्रायः। सिद्धान्तिनः अभिप्रायः कः इति चेत् प्रतिपर्यायं यच्छब्द आवृत्तिः क्रियते चेदपि सर्वस्याः अपि पृथिव्याः एकः जीवः नियन्ता कथं भवितुमर्हति? पृथिव्याः एको नियन्ता, अन्तरिक्षस्य अपरो नियन्ता इति लभ्येत। परन्तु पृथिव्याः सर्वस्याः अपि एको नियन्ता इति वक्तुं न शक्यते। एतत् सर्वं सूचयति यदि एक एव सन् सर्वलोक सर्वभूत सर्वदेवादीन् नियामयति इति। तथा हि उद्दालकप्रश्नः यः इमं च लोकं परं च लोकं सर्वाणि च भूतानि यः अन्तरायमयति इति उपक्रम्य तम् अन्तर्यामिनं ब्रूहि इति। तस्य च उत्तरं यः पृथिव्यां तिष्ठन् इति। एकस्यैव विषये प्रश्नः कृतः, यः पृथिव्यां तिष्ठन् इत्यादिः उत्तर वाक्यविशेषः यः पृथिव्यां तिष्ठन् इत्यादिः उत्तरः वाक्यविशेषः। तत्र उत्तरभूतः वाक्य यः पृथिव्यां तिष्ठन् इत्यादिः समाधानभूतः वाक्यविशेषः। तर्हि किमायाति? एक एव सर्वस्यापि नियन्ता सर्वान्तरः इति उद्दालकप्रश्नस्य समाधानं लब्धम्। तत्त्वं जीवे न भवति। तदेतत् सर्वान् लोकान् सर्वाणि च भूतानि सर्वान् देवान् सर्वान् वेदान् सर्वाश्च यज्ञान् अन्तःप्रविश्य सर्वप्रकारनियमनं सर्वशरीरतया सर्वस्य आत्मत्वं च सर्वज्ञाद् अन्यस्य न सम्भवति। अयमाशयः सर्वान् पदार्थान् तत्र निर्दिष्टान् अन्तःप्रविश्य सर्वप्रकारेण नियमनम् एकः अंशः। सर्वशरीरतया सर्वस्य आत्मत्वम् सर्वशरीरतया सर्वस्य आत्मत्वम् एतादृशम् उच्यमानं धर्मजातं सर्वज्ञस्य सत्यसङ्कल्पस्य पुरुषोत्तमस्य भवति, अन्यस्य न भवति। श्रुत्यन्तरं पश्यतु अन्तःप्रविष्टशाक्ताजनानां तैत्तिरीये एव तत्सृष्ट्वा तदेवान् प्राविशति पितरौ प्रविश्य सत्यत्यभवत् इति इत्यादीनि उपनिषदानि वाक्यानि परमात्मन एव सर्वस्य प्रशासितृत्वं सर्वस्य आत्मत्वम् इत्यादीनि वदन्ति। एवं सुबालोपनिषदपि ग्राह्य नैवेह किंचन अग्र आसीत् अमूलम् अनाधारम् इमा प्रजाः प्रजायन्ते दिव्यो देव एको नारायणः चक्षुश्च द्रष्टव्यं च नारायणः श्रोत्रं च श्रोतव्यं च नारायणः इत्यारभ्य अन्तःप्रविष्ट अन्तःशरीरे निहितो गुहायाम्
अजय एको नित्यः यस्य पृथ्वी शरीरं यः पृथिवी मंत्रो तत्र सुबालोपनिषदि नैवेह किंचन अग्रासीत् पूर्वं किमपि नासीत् अमूलम् अनाधारम् इमा प्रजाः प्रजायन्ते दिव्यो देव एको नारायणः तत्र अमूलम् अनाधारम् इमा प्रजाः प्रजायन्ते इत्यस्ति किल तस्य अर्थः तत्र कारणं विना एताः प्रजाः जायन्ते इति न तत्र एवं शंका अमूलम् अनाधारम् इमाः प्रजाः प्रजायन्ते इति शंकायां तत्र किमुच्यते चक्षुश्च द्रष्टव्यं च नारायणः श्रोत्रं च श्रोतव्यं च नारायणः इत्यारभ्य भगवतः प्रशंसां कृत्वा अन्तःशरीरे निहितः गुहायाम् अजय एकः नित्यः अन्तःशरीरे निहितः गुहायाम् इति शरीरस्य विशेषणम् अथवा शरीरे या गुहा वर्तते हृदय गुहा अन्तः तत्र निहितः एकः नित्यः यस्य पृथ्वी शरीरं यः पृथिव्यन्तरे सञ्चरन् इयं पृथिवीरवेद यस्य आपशरीरम् इत्यादिना उक्तमस्ति अन्ते यस्य मृत्युशरीरम् इति तमः पदार्थः उक्तः यो मृत्युमन्तरे सञ्चरन् यं मृत्युर्न वेद एष सर्वभूतान्तरात्मा अपहरपात्मा दिव्यो देव एको नारायणः इति परस्तेव ब्रह्मणः सर्वात्मत्वं सर्वशरीरत्वं सर्वस्य नियन्तृत्वं च प्रतिपाद्यते स्वाभाविकं च अमृतत्वं परमात्मन एव धर्मः कुत्र स्वाभाविकम् अमृतत्वम् उक्तम् इति चेत् अत्र अन्तर्याम्यमृतः इत्यत्र स्वाभाविकम् अमृतत्वम् उक्तम् तच्च अमृतत्वं परमात्मनः एव धर्मः इति तत्र सुबालोपनिषदः अर्थः तत्र समयान्तरे उच्यते भाष्यकारेण स्वाभाविकम् अमृतत्वम् इत्यनेन अत्रत्य अमृतशब्दः तत्र प्रतिपादकत्वेन विवक्षितः स्वाभाविकम् अमृतत्वम् इति कुतः उक्तम् इति चेत् स्वाभाविक अमृतत्वस्य औपाधिक अमृतत्वस्य च मध्ये औपाधिक अमृतत्वं विलम्बित प्रतीतिकं वर्तते उपाधि प्रतिपत्त्यधीन प्रतिपत्ति स्वाभाविकम् अमृतत्वं तथा नास्ति इति कृत्वा स्वाभाविकम् अमृतत्वमेव ग्राह्यम् स्वाभाविकम् अमृतत्वं च परमात्मनः एव धर्मः स्वाभाविकमिति शब्दस्य अर्थः निरुपाधिकमिति निरुपाधिकमिति शब्दस्य अर्थः अनन्याधीनम् इति स्वाभाविकं च अमृतत्वं परमात्मनः एव धर्मः न च परस्य आत्मनः करणायत्वं दृष्टत्वादिकम् तत्र पूर्वपक्षी उक्तवान् दृष्टा श्रोता इति अत्र वर्तते दृष्टृत्वं तावत् करणायत्त ज्ञानाश्रयत्वं तच्च जीवस्यैव सम्भवति परमात्मनः न सम्भवति इत्युक्तम् अत्र परमात्मनः करणायत्त दृष्टृत्वं मास्तु स्वभावतः सर्वज्ञः सः स्वभावतः सत्यसङ्कल्पः इति कृत्वा स्वतः एव श्रुतिः वर्तते पश्यत्य चक्षुः स्वशृणोत्यकरणः अपाणिपादौ जवनो गृहीत तत्र प्राकृत शरीरादिकं तत्र निषिद्धं वर्तते भगवतः दिव्यमङ्गलविग्रहे चक्षुरादिकं वर्तते परन्तु सः तेन चक्षुरादिना न पश्यति एवञ्च पूर्वोक्त प्रश्नस्य समाधानम् आगतम् दर्शनं नाम चक्षुरिन्द्रियजन्यज्ञानं न किन्तु रूपादि साक्षात्कारः रूपसाक्षात्कारः दर्शनं शब्दसाक्षात्कारः श्रवणम् न च रूपादि साक्षात्कारः कर्मतिरोहित स्वाभाविक ज्ञानस्य जीवस्य चक्षुरादि कारणजन्म परस्य तु स्वतः एव न च इति न स च
सच रूपादि साक्षात्कारः सच रूपादि साक्षात्कारः कर्म तिरोहित स्वाभाविक ज्ञानस्य कर्मणा तिरोहितं स्वाभाविकं ज्ञानं यस्य तस्य जीवस्य चक्षुरादिना भवति परमपुरुषस्य तावत् स्वतः एव भवति कर्णायुक्त ज्ञानत्वं नास्ति नान्योतोऽस्ति द्रष्टा इति श्रुतिः पूर्वपक्षिणा उपात्ता दृष्टान्तर निषेधः तत्र कृतः वर्तते दृष्टान्तर निषेधेन किं लभ्यते इति चेत् द्रष्टुरेव अन्तर्यामित्वोपदेशात् नान्योतोऽस्ति द्रष्टा इति एतदपेक्षया अन्यः द्रष्टा नास्ति इति दृष्टान्तर निषेधः क्रियते पूर्वपक्षी तत्र उक्तवान् रूपादि साक्षात्कारः जीवपरयोः साधारणः स च निषेद्धुं न शक्यते कर्णायत्त ज्ञानवत्वं तु जीवस्यैव सम्भवति इति कृत्वा तदन्यस्य निषेद्धुं शक्यत्वम् इत्यर्थः इति श्रुतप्रकाशिका पूर्वपक्षे यदि द्रष्टृशब्देन कर्णायत्त ज्ञानवान् उच्यते तर्हि कर्णायत्त ज्ञानवान् जीवः तदपेक्षया अन्यः द्रष्टा नास्ति कर्णायत्त ज्ञानवान् अन्यो नास्ति कर्णायत्त ज्ञानम् अन्यो नास्ति यदि रूपादि साक्षात्कारवानेव दृष्टादिशब्दैः विवक्षितः तर्हि रूपादि साक्षात्कारवान् जीवैव परमात्मापि नान्योतोऽस्ति द्रष्टा इति वक्तुं न शक्यते यदि भवान् दृष्टशब्देन परमात्मा स्वीक्रियते यदि भवान् दृष्टशब्देन परमात्मानं स्वीकरोति तर्हि परमात्मा भिन्नः अन्यः अपि रूपादि साक्षात्कारवान् अस्ति किल तर्हि नान्योतोऽस्ति द्रष्टा इति कथं वक्तुं शक्यते इति पूर्वपक्षे उक्तम् तत्र सिद्धान्ती वदति नान्योतोऽस्ति द्रष्टा इत्यनेन तस्य नियन्तुः नियन्त्रान्तर प्रतिषेधः क्रियते तस्य नियन्तुः नियन्त्रान्तर प्रतिषेधः क्रियते दृष्टान्तर प्रतिषेधः न क्रियते दृष्टान्तर प्रतिषेधः क्रियते चेत् रूपसाक्षात्कारवान् अन्यः जीवः वर्तते किल इति प्रश्नः स्यात् अतः दृष्टान्तर निषेधः क्रियते नियन्त्रान्तर निषेधः क्रियते नान्योतोऽस्ति द्रष्टा अस्मात् अन्यः द्रष्टा नास्ति अस्मात् नियन्तुः अन्यः द्रष्टा नियन्ता नास्ति अत्र श्रुतप्रकाशित अदृष्टो द्रष्टा इत्यत्र पृथिव्यादि नियाम्य अदृष्टः तत्तन्नियन्तरूप द्रष्टा उक्तः अदृष्टो द्रष्टा इति तत्र नियन्ता पृथिव्यादिभिः अदृष्टः कश्चित् उक्तः तदपेक्षया अन्यः कश्चित् नियन्ता अस्ति वा इति पृष्टे नान्योतो अस्ति द्रष्टा अयं यः द्रष्टा नियन्तृत्वेन उक्तः तदपेक्षया नियन्ता द्रष्टा अन्यः नास्ति इत्यर्थः एषत आत्मा सतात्मा इति च पर्यायभेदेन एषत आत्मा इति काण्डशाखायां सतात्मा इति माध्यन्दिशाखायां तत्र तै इति व्यतिरेकविभक्तिनिर्देशोऽपि जीवात्मा भिन्नत्वं परमात्मनः वदति ते जीवविशेषस्य आत्मतया वर्तमानः अन्यः इति किल अर्थः न च स्मार्तम् अथधर्माभिलापात् शारीरश्च स्मार्तं नाम स्मृत्युक्तं प्रधानं स्मृतिसिद्धं प्रधानं शारीरः जीवः स्मार्तं च शारीरश्च नान्तर्यामि अतद्धर्माभिलापात् तयोः अतद्धर्मः असम्भावितधर्मः तस्य अभिलापात् इति कोऽर्थः स्वभावतैव सर्वस्य द्रष्टृत्वं सर्वस्य नियन्तृत्वं सर्वस्य आत्मत्वं स्वतैव अमृतत्वं च तयोः न संभावनागन्धमर्हति स्वभावतैव सर्वद्रष्टृत्वं सर्वनियन्तृत्वं सर्वात्मत्वं स्वतैव अमृतत्वं च तयोः न संभावनागन्धमर्हति किल यदुक्तं भवति
यथा स्मार्तम अचेतनम सर्वज्ञत्व नियंत्रत्व सर्वात्मत्वादिकं नार्हति तथा जीवोऽपि अतद्धर्मत्वात् एतत् सर्वं नार्हति। अमीषां गुणानां परमात्मनि अन्वयः प्रत्येगात्मनि व्यतिरेकश्च सूत्रद्वयेन दर्शितः। अत्र न च स्मार्तम् अतद्धर्माभिलापात् शारीरश्च इत्यत्र प्रधाने अभावः उक्तः। एतद्धर्माणाम् असम्भावितत्वम् उक्तम्। प्रधाने कुतः उच्यते? केनापि पृष्टं वा अन्तर्यामित्वेन प्रधानं स्वीक्रियते इति चेत् यथा प्रधाने इदं सर्वम् असम्भावितं तथा शारीरे जीवेपि असम्भावितम् इति कथनार्थम् उक्तम्। एवञ्च सूत्रद्वयेन प्रत्यगात्मनि नान्वयः अमीषां गुणानां परमात्मन्येव अन्वयः इत्युक्तम्। निरपेक्षञ्च हेत्वन्तरमाह उभयेऽपि भेदेन येनमधीयते। उभये माध्यमदिनाः काण्ड्वाश्च अन्तर्यामिणः नियाम्यत्वेन वागादिभिः अचेतनैः समम् येनं शारीरमपि विभज्य अधीयते। उभये माध्यमदिनाः काण्ड्वाश्च अन्तर्यामिणो नियाम्यत्वेन वागादिभिः अचेतनैः सह येनं शारीरमपि विभज्य अधीयते। अयमाशयः वागादिभिः सह यथा विभागः अभिहितः तद्वत् आत्मना सह अपि विभागः अभिहितः वर्तते परमात्मनः। येनम् अन्तर्यामिणम् कथम्? अथवा येनं शारीरम् अन्तर्यामिणो नियाम्यत्वेन वागादिभिः विभज्य यथा अभिधानम् तथा अन्तर्यामिणो नियाम्यत्वेन शारीरमपि विभज्य अधीयते, भिन्नतया अधीयते, परन्तु भेदेन अधीयते। भेदेन नाम यो विज्ञाने तिष्ठति तत्र अस्ति काण्डशाखायाम्, अत्र तिष्ठन् अस्ति। यात् प्रतिष्ठन्नात्मनोऽन्तरो यमात्मानवेदस्यात्मा शरीरं यात्मानोऽन्तरो यमयति सतात्मान्तर्याम्यमृता इति माध्यमदिनाः यो विज्ञाने तिष्ठन् इति च काण्ड्वाः परमात्मनियाम्यतया तस्माद् विलक्षणत्वेन येनमधीयते। येनं शारीरं परमात्मविलक्षणतया न विभज्य इत्यस्य अर्थः अधीयते। अतः अन्तर्यामी प्रत्येगात्मनः विलक्षणः अपहदवात्मा परमात्मा नारायणः इति सिद्धम्। अस्मिन् अधिकरणे भगवतो भाष्यकारस्य निर्मतः अत्र नारायणशब्दः बहुवारं प्रयुक्तः। पुरुषोत्तम शब्दात् व्यक्तिगतन्यस्य पुरुषोत्तम शब्दोऽपि प्रयुक्तः। अपहदवात्मा नारायणः इति अस्ति। एवं पुरुषोत्तमात् अन्यस्य न सम्भवति इति पुरुषोत्तम शब्दोऽपि अत्र प्रयुक्तः। अदृश्यत्वादिगुणतः धर्मोक्तेः इति सूत्रम्। पूर्वाधिकरणम् अन्तर्याम्यधिकरणम्। तस्मिन् अधिकरणे अदृष्टो दृष्ट इति दृष्टृत्वादिभिः चेतनधर्मैः नियंतृत्वादिभिः परमात्मधर्मैश्च सहितेन अदृश्यत्वेन अंतर्यामी परमात्मा इत्युक्तम्। अस्मिन् अधिकरणे चेतन धर्मादिरहित केवल अदृश्यत्व प्रतिपादकं वाक्यं प्रधानपरमेव भवितुमर्हति। रूपादिमत पृथिव्यादिगत दृश्यत्व निषेधस्य धर्म्यंतर प्रतिपत्तौ गौरवेण
पृथिव्यादि कारणावस्था प्रधान उपस्थापकत्वात् इति शंकया उत्थानात् संगतिः इति श्रुतप्रकाशिका। अस्य अर्थः अदृष्टो दृष्टा इति वाक्यम् अन्तर्यामी ब्राह्मणे वर्तते। तत्र अदृश्यत्वं परमात्मने उक्तम्, परन्तु तस्मिन् प्रकरणे सर्वनियन्त्रत्वरूप धर्मोऽपि उक्तः। तत्रैव दृष्टृत्वमपि उक्तम्। दृष्टृत्वं चेतनधर्मः, सर्वचेतनाचेतननियन्त्रत्वं परमात्मधर्मः। तदुभयसहित अदृश्यत्वम् आदाय तदुभयसहितम् अदृश्यत्वं परमात्मन्येव सम्भवति इति पूर्वाधिकरणे उक्तम्। कथम्? यद्यपि दृष्टृत्वादिः चेतनधर्मः जीवे सम्भवति, अदृश्यत्वञ्च प्रकृतौ मूलभूतायां सम्भवति, तथापि सर्वचेतनाचेतननियन्तृत्व प्रभृतिः धर्मः अपि अत्र उक्तः वर्तते। तत्सहित अदृश्यत्वं परमात्मन्येव सम्भवति इति तत्र निर्णयः कृतः। अस्मिन् अधिकरणे चेतनधर्मान् विहाय केवल अदृश्यत्वप्रतिपादकं वाक्यं दृश्यते। तद्वाक्यं प्रधानपरमेव भवितुमर्हति इति पूर्वपक्षः क्रियते। कथम् इति चेत् रूपादिमत् पृथिव्यादिगतं यत् दृश्यत्वं तस्य यो निषेधः सः निषेधः पृथिव्यादि विजातीय पदार्थे न कल्प्यते। रूपादिमत् पृथिव्यादिगतं दृश्यत्वं लोके, तस्य दृश्यत्वस्य निषेधः किन्निष्ठः इति चेत् रूपादिमत् पृथिव्यादि सदृशपदार्थनिष्ठः एव। यदि तच्च अदृश्यत्वं चेतनगतम् इति वा परमात्मगतम् इति वा उच्यते, तर्हि दृश्यत्वं यन्निष्ठं प्रसिद्धं वर्तते तस्य निषेधः तद्विजातीयनिष्ठः इति स्वीकृतो भवेत्। तत् अनुशासनविरुद्धं नञ्युवयुक्तम् अन्यसदृशाधिकरणे तथा हि अर्थगतिः इति वैयाकरणः। नञः इवार्थे प्रयोगः इति। इवार्थः सादृश्यं तत् कुत्र भवति? सदृशे भवति। तद्वत् नञर्थः अभावोऽपि सदृशनिष्ठः एव ग्राह्यः इति तस्य अनुशासनस्य अर्थः। नञ इव युक्तम्
अन्य सदृशाधिकरणे तथा ही अर्थगति इति। एवंच रूपादिमत पृथिव्यादिगत दृश्यत्वस्य यो निषेधः सः रूपादिमत पृथिव्यादि सदृशनिष्ठो ग्राह्यः। सदृशः कः भवितुमर्हति? अदृश्यत्वेन उच्यमानः। तत्र मूलावस्थः पृथिव्यादिरेव नाम प्रधानमेव भवितुमर्हति। एवञ्च अदृश्यत्वेन उच्यमानः प्रधानपदार्थः एव इति शङ्कया अत्र उत्थानं भवति। सङ्गतिः अथर्वणिकाः अधीयते। अथ परा यया तदक्षरम् अधिगम्यते यत् अदृश्यम् अग्राह्यम् अगोत्रम् अवर्णम् अचक्षुश्रोत्रम् तदपाणिपादम् नित्यम् विभुम् सर्वगतम् सुसूक्ष्मम् तदव्ययम् यद्भूतयोनिम् परिपश्यन्ति धीराः इति। तथा उत्तरत्र अक्षरात् परतः परः इति। अत्र श्रुतप्रकाशिकायाम् अदृश्यत्वादिगुणकः इति पुल्लिङ्गनिर्देशः वर्तते। तत्र किमस्ति? अदृश्यत्वादिगुणकशब्देन अक्षरं पुल्लिङ्गनिर्देशेन अक्षरात् परतः परश्च द्वयमपि विशीक्रियते। तत्र एवमस्तः। एवम् अदृश्यत्वादिगुणकः इति शब्देन अक्षरं गृहीतम्। पुल्लिङ्गनिर्देशेन अक्षरात् परतः परश्च अक्षरात् परतः परश्च इत्यस्ति वा? परश्च इति द्वयमपि विषयीक्रियते इति अन्वयः। अथ परा यया तदक्षरमधिगम्यते इत्यत्र अक्षरशब्दः पुल्लिङ्गेन न निर्दिष्टः, परन्तु अदृश्यत्वादि गुणकतया निर्दिष्टः। अदृश्यत्वादि गुणकः धर्मोक्तेः इति सूत्रमस्ति। अदृश्यत्वादि गुणकत्वेन अक्षरं कुत्र प्रतिपादितं? यया तदक्षरम् अधिगम्यते इत्यत्र अदृश्यत्वादि गुणकत्वेन अक्षरम् उक्तम्। यत् अदृश्यम् अग्राह्यम् इत्यनेन तत्र अदृश्यत्वादि गुणकत्वम् उक्तम्। अदृश्यत्वादि गुणकः इति पुल्लिङ्गनिर्देशेन अत्र अदृश्यत्वादि गुणकः कश्चित् पदार्थः पुल्लिङ्गनिर्दिश्यमानः पदार्थः श्रुतौ वर्तते इति ज्ञाप्यते। स च कः? अक्षरात् परतः परः। पुल्लिङ्गनिर्देशेन अक्षरात् परतः परः दृश्यते। तत्र अदृश्यत्वादि गुणकत्वकथनेन यया तदक्षरम् अधिगम्यते इत्यत्र अदृश्यत्वादि गुणकत्वेन उच्यमानः पदार्थः दृश्यते। अतः वाक्यद्वयमपि भगवता भाष्यकारेण अत्र स्वीकृतम् इत्यभिप्रायः। अत्र सन्देहः किम् अदृश्यत्वादि गुणकम् अक्षरम् अक्षरात् परतः परश्च प्रकृतिपुरुषौ अथ उभयत्र परमात्मैव। यया तदक्षरमधिगम्यते इत्यत्र
अक्षरशब्देन प्रकृतिः उच्यते। अक्षरात् परतः परः इत्यत्र पुरुषः उच्यते। एवञ्च पूर्वपक्षे एकं वाक्यं प्रकृतिपरम्, अक्षरात् परतः परः इत्यत्र अपरं वाक्यं चेतनपरम्, परतः अक्षरात् परः इति अन्वयः। परभूतात् अक्षरात् प्रधानात् परः यः चेतनः जीवः इति। सिद्धान्ते तु किम् उच्यते? यातदक्षरमधिगम्यते इत्यत्र अक्षरशब्दस्य परमात्मा अर्थः। अक्षरात् परतः परः इत्यत्र अक्षरात् प्रकृतेः परः यः चेतनः तस्मादपि परः परमात्मा इत्यर्थः। उभयत्र परमात्मा उच्यते। पूर्वम् अक्षरशब्देन उच्यते, द्वितीयं परः इत्यनेन उच्यते। किं तावत् प्राप्तं प्रकृतिपुरुषः इति? कुतः? अस्य अक्षरस्य अदृष्टो दृष्टा इत्यादाविव न दृष्टृत्वादिः चेतनधर्मविशेषः इह श्रूयते। तदेव पूर्वोक्तं श्रुतप्रकाशिकायां तदत्र भाष्ये उच्यते। अदृष्टो दृष्टा इति पूर्वाधिकरणे यथा अदृष्टे वस्तुनि दृष्टृत्वम् उक्तं तच्च चेतनगतमेव इति निर्णीतं। तद्वत् चेतनधर्मः कश्चित् अस्मिन् अक्षरे न श्रूयते। अक्षरात् परतः परः इति च कथम् अन्वेति चेत् सर्वस्माद् विकारात् परभूतात् अक्षरात् परतः अक्षरात् सर्वस्माद् विकारात् परभूतात् अक्षरात् प्रधानात् परः क्षेत्रज्ञः समष्टिपुरुषः प्रतिपाद्यते। अत्र समष्टिपुरुषः इति शब्दः वर्तते। समष्टिपुरुषः इति शब्दस्य सिद्धान्ते ब्रह्मार्थः चतुर्मुखः स्वशरीरे ब्रह्माण्डे वर्तमानः सः जीवान् स्थापयित्वा एकैकं जीवं तस्मात् तत्र गृहीत्वा सृजति इति वदन्ति। अतः जीवसमुदायस्य आश्रयः सः इति कृत्वा समष्टिपुरुषः इत्युच्यते। अत्र क्षेत्रज्ञः समष्टिपुरुषः इत्यस्ति किल, अत्र तावत् समष्टिपुरुषः इत्यनेन चित् समष्टिः उच्यते। अव्यक्तम् अक्षरे लीयते, अक्षरं तमसि लीयते इत्यत्र या चित् समष्टिः उक्ता सा चित् समष्टिः उच्यते। अथवा क्षेत्रज्ञः समष्टिपुरुषः इत्यनेन शुद्धजीवः उच्यते। अव्यक्तम् अक्षरे लीयते इत्यत्र शुद्धजीवः नास्ति,
अव्यक्तम् अक्षरे लीयते इति कथनेन अव्यक्तस्यापि लयस्थानभूतः अक्षरशब्दवाच्यः चित्समष्टिरिति उच्यमानः शुद्धजीवः नास्ति, तत्र अचिदंशोऽपि भवति। सः समष्टिपुरुषः इत्यनेन स्वीक्रियताम्, अथवा शुद्धजीवः अत्र समष्टिपुरुषशब्देन उक्तः इति स्वीक्रियताम्। परन्तु परमात्मा न स्वीक्रियते। तदेव अत्र उच्यते यदुक्तं भवति इत्यादिना विशदयति। रूपादिमत् स्थूलरूप अचेतन पृथिव्यादिभूताश्रयं यत् दृश्यत्वादिकं प्रतिषिध्यमानं पृथिव्यादि सजातीय सूक्ष्मरूप अचेतनमेव उपस्थापयति, तच्च प्रधानमेव। रूपादिमत् स्थूलरूप अचेतन पृथिव्यादिभूताश्रयं दृश्यत्वादिकं प्रतिषिध्यमानं पृथिव्यादि सजातीय सूक्ष्म रूप अचेतनमेव उपस्थापयति, तच्च प्रधानमेव। नैव युक्तन्यायः। पृथिव्यादिभूताश्रयम् इत्यत्र पृथिव्यादिभूतवृत्ति इत्यर्थः। पृथिव्यादिभूतवृत्ति यत् दृश्यत्वादिकं निषिध्यते, तेन किं भवति? इदं दृश्यत्वं निषिध्यते चेत् एतन्निष्ठं दृश्यत्वं निषिध्यते। एतन्निष्ठ दृश्यत्वस्य अभावः कुत्र भवति इति चेत् एतत् सजातीये एव भवति। तत् प्रधानमेव, सूक्ष्मरूप अचेतनमेव उपस्थापयति, तच्च प्रधानमेव इति। तदन्यार्थक नञ् भवति। तदन्यार्थक नञुपशिष्टाः अब्राह्मणादिशब्दाः ब्राह्मणादि भिन्न अर्थकाः तत्सदृशान् क्षत्रियादीन् एव उपस्थापयति, न तु पश्वादिकम् इति। एवं विषयः मीमांसायामपि विचारितः। समानम् इतरति शेनेन इति वाक्यम्। ईश्वरनाम कश्चित् सोमविकारः, सोमविकृतिभूतः यागः। तत्र केचित् धर्माः उक्ताः, प्रकृतितः प्राप्ताः। अन्येषां धर्माणां विषये तत्र उक्तमस्ति समानम् इतरच्छेनेन। इतरति इत्युक्तम्। तत्र इतरत्वं सादृश्यघटितम् इति विचारः तत्र कृतः। शेनस्य ये विशेषधर्माः, विशेषधर्मा नाम प्रकृतिवद्विकृतिः कर्तव्या इत्यनेन न प्राप्ताः विशेषधर्माः, ते धर्माः अत्र प्राप्नुवन्ति इति स्थितिः। तत्र इतरशब्दार्थविचारे एवम् उक्तमस्ति पूर्वमीमांसायामपि। तस्मात् परत्वञ्च समष्टिपुरुषस्यैव प्रसिद्धम्। प्रकृतेः परः कः? समष्टिपुरुषः एव। समष्टिपुरुषशब्दस्य अर्थः चेतनः।
तदधिष्ठितञ्च प्रधानं महदादि विशेष पर्यन्तं विकारजातं प्रसूते इति तत्र दृष्टान्ताः उपन्यस्यन्ते। तदधिष्ठितञ्च प्रधानं महदादि विशेष पर्यन्तं इत्यत्र विशेष शब्देन घटपटादयः दृश्यन्ते। महदाद्या विशेषान्ताः चण्डम् उत्पादयन्ति इत्यस्ति किल, तत्र विशेषशब्दस्य पृथिवीपर्यन्तमर्थः, घटपटादिपर्यन्तं नार्थः। महदादिविशेषपर्यन्तं विकारजातं प्रसूते इत्यत्र प्रधानं महदादिविशेषपर्यन्तं विकारजातं प्रसूते इति तत्र दृष्टान्ताः उपन्यस्यन्ते। तदधिष्ठितं यत् प्रधानं महदादिविशेषपर्यन्तं विकारजातं प्रसूते इति तत्र दृष्टान्ताः उपन्यस्यन्ते इत्यस्ति। तत्र विशेषशब्दस्य अर्थः घटपटादिपर्यन्तम् इत्यर्थः। महदाद्या विशेषान्ता चण्डमुत्पादयन्ति तत्र विशेषशब्दस्य पृथिव्यादिपर्यन्तमेव अर्थः, घटपटादि पर्यन्तं नार्थः। यदा अण्डम् उत्पादयन्ति इत्यस्ति, घटपटादिकं तत्रैव उत्पाद्यते चेत् अण्डसृष्टेः पूर्वतन अवस्था तत्र उच्यते, तत्र विरोधः भवति। तत्र दृष्टान्ताः उच्यन्ते। यथोर्णनाभिसृजते गृह्णते च यथा पृथिव्याम् ओषधयः सम्भवन्ति यथा ततः पुरुषात् केशलोमानि तथाक्षरात् सम्भवति विश्वम् इति तत्र दृष्टान्तः उच्यन्ते। तत्र नाम प्रधानं चेतनाधिष्ठितमेव महदादिविशेषपर्यन्तं विकारजातं प्रसूते इत्यत्र दृष्टान्तः। समष्टिपुरुषशब्दस्य शुद्धचेतनः इत्यर्थः। सांख्यमते स्थित्वा पूर्वपक्षः अत्र प्रचलति। सांख्यमते स्थित्वा पूर्वपक्षः प्रचलति। तर्हि चेतनाधिष्ठितं प्रधानं जगत् सृजति इति सांख्यस्थितिः। तत्र यथा ऊर्णनाभिः सृजते गृह्णते च, ऊर्णनाभिर्नाम कश्चित् जन्तुविशेषः। ऊर्णनाभिः तत्र अष्टावक्रः इति उच्यते। ऊर्णनाभिः तत्र स्व आस्येन सर्वम् अपि सृजति, अनन्तरं नाशयति। यथोर्णनाभिः सृजते गृह्णते च यथा पृथिव्याम् ओषधयः सम्भवन्ति, पृथिव्याम् ओषधयः सम्भवन्ति यथा सतः पुरुषात् केशलोमानि, यथा सतः पुरुषात् जीवतः पुरुषात् केशलोमानि भवन्ति तथा अक्षरात् सम्भवति विश्वमिति तत्र दृष्टान्ताः उपन्यस्यन्ते। अक्षरात् प्रकृतेः सृष्टिः भवति इत्यत्र यथोर्णनाभिसृजते गृह्णते च यथा पृथिव्याम् ओषधयः सम्भवन्ति यथा सतः पुरुषात् केशलोमानि इति सांख्यमतरीत्या या सृष्टिः तस्याः सृष्टेः दृष्टान्ताः उपन्यस्यन्ते मुण्डकोपनिषदि अत्रैव। अतः अस्मिन् प्रकरणे प्रधानपुरुषाय प्रतिपाद्यते इति। एवञ्च सति पृथिव्यां चेतन अधिष्ठितत्वं नास्ति। पृथिव्यां चेतन अधिष्ठितत्वं नास्ति। कुतः नास्ति? पृथिव्यां चेतनाधिष्ठितत्वं कुतः नास्ति? सांख्यमतरीत्या उच्यते किल। चेतन तावत् वर्तते किल, पुरुषोऽस्ति भोक्तृभावादिति सांख्यमतम्। पुरुषस्तु
तत्र वर्तते, अधिष्ठातृत्वेन वर्तते। तैः उच्यमानम् अधिष्ठातृत्वम् अन्यत् तदेव, परन्तु पुरुषः तत्र अस्ति, पुरुषोऽस्ति भोक्तृभावादिति इति वदन्ति। तत्र पुरुषः अस्ति इति हेतोरेव प्रकृतिः एतादृशकार्यं करोति। अतः अस्मिन् प्रकरणे प्रधानपुरुषावेव प्रतिपाद्यते इति पूर्वपक्षः। तत्र सिद्धान्तः अदृश्यत्वादिगुणकः परमात्मा, धर्मोक्तेः अदृश्यत्वादिगुणकः अक्षरात् परतः परश्च परमात्मा। कुतः तद्धर्मोक्तेः, तस्य परमात्मनः ये धर्माः सर्वज्ञत्वादयः ते अत्र उच्यन्ते। यः सर्वज्ञः सर्ववित् यस्य ज्ञानमयं तपः तस्मादेतद् ब्रह्म नामरूपम् अन्नं च जायते इति मुण्डके वर्तते। तस्माद् एतद् ब्रह्म, ब्रह्मशब्दस्य प्रकृतिः अर्थः तत्र। तस्माद् एतद् ब्रह्म नाम रूपम् अन्नं च जायते इत्यस्ति। तद्धर्मोक्तेः इत्यादिना सर्वज्ञत्वादिकाः तस्यैव धर्माः उच्यन्ते। तथा हि यया तदक्षरम् अधिगम्यते इत्यादिना अदृश्यत्वादिगुणकम् अक्षरम् अभिधाय, यया तदक्षरम् अधिगम्यते इत्यादिना अदृश्यत्वादि गुणकः अक्षरः उक्तः। अदृश्यम् इत्यस्य इंद्रिया अदृश्यम्, अनुमानादि अवेद्यम् इत्यर्थः उक्तः। अथवा अदृश्यम् ज्ञानेन्द्रिय अविषयः, अग्राह्यम् पाण्यादि कार्य हानोपानादि अविषयः, नाम कर्मेन्द्रिय अविषयः। अदृश्यम् ज्ञानेन्द्रिय अविषयः, अग्राह्यम् कर्मेन्द्रिय अविषयः इति रीत्या तत्र उक्तं वर्तते। अदृश्यम् अग्राह्यम् अगोत्रम् इत्यस्ति। एतस्य सर्वस्यापि व्याख्यानम् अत्र श्रुतप्रकाशिकायां नास्ति, परन्तु कुत्रचित् सर्वं वर्तते। महापूर्वपक्षे अगोत्रं नामरहितं रूपरहितम् इत्यादिकं तत्र महापूर्वपक्षे नास्ति। महासिद्धान्ते एव, महापूर्वपक्षे एव सिद्धान्ते अस्ति। इदं वाक्यं तु सिद्धान्तेपि वर्तते, श्रुतप्रकाशिकायाम् अर्थवर्णनं कृतमस्ति। अगोत्रम् अवर्णम् अचक्षुश्रोत्रम् इति तद् व्याख्यानं तत्र द्रष्टव्यम्। अत्र तु सामान्यतः ज्ञानेन्द्रियविषयः कर्मेन्द्रियविषयः इति उक्तमस्ति। अक्षरशब्दः, प्रकृत अक्षरशब्दः परमात्मपरः। कथम् इति चेत् यया तदक्षरम् अधिगम्यते इत्यादिना अदृश्यत्वादिगुणकम् अक्षरम् अभिधाय, यया तदक्षरम् अधिगम्यते एतददृश्यम् अग्राह्यमिति अदृश्यत्वादिगुणकम् अक्षरम् उक्त्वा अक्षरात् सम्भवतीह विश्वम् तथा अक्षरात् सम्भवतीह विश्वम् इति तदुपरि वर्तते। तत्र प्रथमखण्डे एव यथा सतः पुरुषात् केशलोमानि तथा अक्षरात् सम्भवतीह विश्वम् इत्युक्तम्। तथा च अक्षरस्य अदृश्यत्वादिगुणकः अक्षरः इत्युक्त्वा तस्मात् अक्षरात्
विश्वस्य सृष्टिः उक्ता तथाक्षरात् सम्भवति विश्वम् इति। अनन्तरं यस्सर्वज्ञ सर्ववित् यस्य ज्ञानमयं तपः तस्मादेतत् ब्रह्म नामरूप अन्नं च जायते इति भूतयोनेः अक्षरस्य सर्वज्ञत्वादिः प्रतिपाद्यते। यथोर्णनाभिः इत्यत्र भूतयोनित्वम् उक्तम्। अक्षरस्य सर्वजगत्सृष्टृत्वम् उक्तम्। तस्य अक्षरस्य सर्वज्ञत्वादिः गुणः वर्तते इति यः सर्वज्ञः सर्ववित् इति वाक्यं प्रतिपादयति। पश्चात् अक्षरात् परतः परः इति द्वितीयमुण्डके वर्तते। तत्र कोऽर्थः प्रकृतम् अधिश्चत्वादिगुणकम् भूतयोनिभूतम् अक्षरम् सर्वज्ञं यदस्ति तदेव अक्षरात् परतः परत्वेन व्यपदिश्यते। यतद् अदृश्यम् इत्यत्र अधिश्चत्वादिगुणकत्वं लब्धम्। यथोर्णनाभिसृजते गृह्णते च इत्यत्र भूतयोनित्वं लब्धम्। यः सर्वज्ञः सर्ववित् इत्यत्र सर्वज्ञत्वादिकं लब्धम्। तत् अक्षरमेव अक्षरात् परतः परः इति सर्वस्मात् परत्वेन उक्तं वर्तते। अतः अक्षरात् परतः परः इत्यत्र भूतयोन्यक्षरमेव वक्तव्यं चेत् तदनन्तरम् एवम् अर्थवर्णनं कर्तव्यम्। तत्र अक्षरशब्दः पञ्चम्यन्तः। प्रकृतम् अदृश्यत्वादिगुणकम् अक्षरम् नाभिधत्ते। अक्षरात् परतः परः इत्यत्र यतद् अदृश्यमग्राह्यम् इत्यत्र यदक्षरम् उक्तम् तदक्षरमत्र नोच्यते। पूर्वपक्षी तथैव उक्तवान्। यया तदक्षरम् अधिगम्यते इत्यत्र प्रधानम् उक्तम्। अक्षरात् परस्मादक्षरात् परः इति पुरुषः उच्यते इति पूर्वपक्षः। सिद्धान्ती वदति तत्र अक्षरशब्दस्य भूतयोनि अक्षरमर्थः परमात्मा अर्थः। द्वितीय पञ्चम्यन्तः अक्षरशब्दः प्रकृतः पञ्चम्यन्तः अक्षरशब्दः भूतयोन्यक्षरपरः न। अयम् अक्षरशब्दः सर्वज्ञस्य विश्वयोनेः सर्वस्मात् परत्वेन तदन्यस्य परस्य असम्भवात्। अतः अत्र पञ्चम्यन्तः अक्षरशब्दः भूतसूक्ष्मम् अचेतनं ब्रूते इति वदति। सिद्धान्ते अक्षरशब्दद्वयं समानार्थकं नास्ति। यया तदक्षरमधिगम्यते इत्यत्र अक्षरशब्दः परमात्मपरः, द्वितीयः अक्षरशब्दः भूतसूक्ष्मभूत प्रधानपरः इति स्थितिः। तस्मात् एतद् ब्रह्म नामरूपं न जायते तत्र कथम् अन्वयः? एवम् अर्थवर्णनं कृतमस्ति। तस्मात् एतद् ब्रह्म नामरूपम् अन्नं च जायते इत्यत्र उपनिषद्भाष्यम्। तस्मात् ब्रह्मणः संकल्पेन सृष्टिन्मुखात् ब्रह्मणः ततो न अभिजायते इति इत्यत्र अन्नशब्दनिर्दिष्टम्। एतद् अव्याकृताख्यं ब्रह्म साक्षात् जायते। अन्नशब्दस्य अव्याकृतं प्रधानमित्यर्थः। तस्मात् संकल्प विशिष्टं ब्रह्म संकल्पेन सृष्टिन्मुखं ब्रह्म तच्छब्दार्थः। सृष्टिन्मुखात् ब्रह्मणः अन्नं ब्रह्म जायते। अन्नम् अव्याकृताख्यं ब्रह्म साक्षात् जायते। तद्वारा नामरूपवत् नामरूपम् इत्यस्य नामरूपवत् इत्येव अर्थः। तद्वारा नामरूपवत् भवति। ब्रह्म परमात्मा अन्नं ब्रह्म जायते, अव्याकृतं प्रधानं जायते, तद्वारा नामरूपवच्च भवति।
प्रकृति द्वारा नामरूपवच्च भवति अद्यते तिच भूतानि इत्युक्तं किल अद्यते अत्ति च भूतानि इत्यत्र किम् उक्तम् अद्यते इत्यनेन अद्यमानम् उक्तम् भोग्यम् उक्तम् अत्ति च भूतानि इत्यनेन भोक्तृ उक्तमस्ति एवञ्च भोग्य भोक्तृरूप प्रपञ्चः अन्नशब्देन उच्यते इति व्याख्यानं कृतमस्ति भोक्तृ भोग्य रूपेण परिणममानं यत् प्रधानं तदेव अन्नशब्देन उच्यते तादृश अन्नरूपम् अव्याकृत प्रधानरूपं ब्रह्म जायते तच्च नामरूपवच्च भवति तद्वारा नामरूपवच्च जायते इत्यर्थः इतश्च न प्रधानपुरुषौ विशेषणभेदव्यपदेशाभ्याञ्च नेतरौ इति सूत्रम् अस्मिन् सूत्रे भगवता समस्तस्य मुण्डकोपनिषत् प्रकरणस्य अर्थः विवृतः वर्तते संग्रहेण विशेषण भेदव्यपदेशाभ्याञ्च नेतरौ विशिष्टः हि प्रकरणम् इदं प्रकरणं प्रधानात् पुरुषाच्च भूतयोन्यक्षरं विशिनष्टि भूतयोन्यक्षरं विशिनष्टि कथं विशिनष्टि एक विज्ञानेन सर्वविज्ञान प्रतिज्ञा उपादनादिभिः विशिनष्टि प्रकृतेः पुरुषाच्च इदं प्रकरणं भूतयोन्यक्षरं विशिनष्टि इति तत्र विशेषकधर्मः कः इति चेत् एकविज्ञानेन सर्वविज्ञान प्रतिज्ञा उपादनादिकम् तथैव भेदव्यपदेशोऽपि वर्तते अक्षरात् परतः परः अक्षरात् इति पञ्चम्यन्तर्देशेन प्रकृतेः परतः इत्यनेन जीवात् भेदः परमात्मनः अत्र प्रतिपाद्यते विशेषण भेदव्यपदेशाभ्याञ्च नेतरौ तथा हि इत्यारभ्य मुण्डक उपनिषत् अर्थः संगृह्यते भगवता स ब्रह्मविद्यां सर्वविद्या प्रतिष्ठाम् अथर्वाय ज्येष्ठपुत्राय प्राह इति आरम्भः कृतः तत्र अंगिराः इति कश्चित् अंगिरः इति अंगिरसः इति कश्चित् अंगिरा इति तत्र ऋषिद्वयम् अत्र उक्तं वर्तते तत्र पश्यन्तु ब्रह्मादेवानां प्रथमस्तम्भूव विश्वस्य कर्ता भुवनस्य गोप्ता सर्वविद्या प्रतिष्ठां स ब्रह्मविद्यां सर्वविद्या प्रतिष्ठा अथर्वाय ज्येष्ठपुत्राय प्राह अथर्वणेयां प्रवदेत ब्रह्म अथर्वात्तां पुरोवाच अंगिरसे तत्त्वतो ब्रह्मविद्यां तत्र अंगिराः इति एकः ऋषिः सः भारद्वाजाय सत्यवाहाय उक्तवान् सः अंगिरसे परावराम् इति पुनः अंगिरः इति ऋष्यन्तरम् उक्तमस्ति उभयत्रापि अंगिरः इत्येव अस्ति ऋषिद्वयम् ईषद् भिन्नं वर्तते अंगिरः शब्देन अंगिरसे अंगिरे इत्यस्ति किल अत्र अंगिरसे इत्येव पाठः वर्तते पुस्तके द्वितीयः तावत् अंगिरः प्रथमस्तावत् अंगिराः ब्रह्मा अथर्वातां पुरोवाच अंगिरे ब्रह्मविद्यां प्रथमतः अंगिरे इत्यस्ति द्वितीयं भारद्वाजः अंगिरसे द्वितीयमस्ति एवम् अंगिरे इति नाम कथम् अंगिरे चतुर्थं भवति
अंगिरे इति अंगिर शब्दः द्वितीयः तावत् अंगिरः शब्दः एकत्र अंगिर शब्दः द्वितीयशब्दस्तु अंगिरः शब्दः अस्तु तत्र ऋषिद्वयम् ईषत् समाननामकं वर्तते तत्र चतुर्मुख अथर्वादि गुरुपरम्परया अंगिरसा प्राप्तान् जिज्ञासुः द्वितीयस्तावत् सकारान्त शब्दः अंगिरसा प्राप्ता सा विद्या शौनकः किं कृतवान् महाशालः नाम विस्तीर्ण शालः इत्यर्थः इति छान्दोग्ये भाष्ये उक्तमस्ति सः शौनको वै महाशालः अंगिरसं विधिवत् उपसन्नः पप्रच्छ कस्मिन् भगवः विज्ञाते सर्वमिदं विज्ञातं भवति भगवः कस्मिन् विज्ञाते सर्वमिदं विज्ञातं भवति एकविज्ञाने सर्वविज्ञानप्रतिज्ञा तत्र आरब्धा ब्रह्मविद्या सर्वविद्याश्रयः भवति इति कृत्वा ब्रह्मविज्ञानेन सर्वं विज्ञातं भवति इति कृत्वा ब्रह्मस्वरूपम् अनेन पृष्टम् सः किं कृतवान् तस्मै होवाच द्वे विद्ये वेदितव्ये इति स्मयेत् ब्रह्मविदो वदन्ति परा चैव अपरा च ब्रह्म प्राप्तुं यः इच्छति तेन द्वे विद्ये वेदितव्ये पाकं पचति इति वत् प्रयोगः द्वे विद्ये वेदितव्ये द्वे विद्ये उपादेये ब्रह्म प्रेक्षुना उपादेये अत्र विद्याशब्दस्य शास्त्रं नार्थः परैः तथा व्याख्यानं क्रियते विद्याशब्दस्य ज्ञानमित्येव अर्थः एकं ज्ञानम् उपासनात्मकं ज्ञानम् अपरं ज्ञानं तत्र ऋग्वेदादिभिः जायमानं ज्ञानं ब्रह्म विषये परोक्ष अपरोक्ष रूपे द्वे विज्ञाने उपादेये इत्यर्थः परोक्ष रूपं ज्ञानं ऋग्वेदादिभिः जायते अपरोक्ष रूपं ज्ञानं उपासनात्मकं ज्ञानम् उभयं तेन उपादेयम् इति तत्र वदति किं परोक्षम् इत्युक्ते शास्त्रजन्यं ज्ञानम् अपरोक्षं ज्ञानं योगजन्यं ज्ञानं तत्र ब्रह्मप्राप्ति उपायभूतम् अपरोक्षं ज्ञानं तच्च भक्तिरूपापन्न उपासनम् इत्युच्यते यमैवैष वृणुते तेन लभ्या इत्यत्र इति अत्रैव विशेष्यमाणत्वात् अत्रैव मुण्डकोपनिषद्येव ज्ञानस्य विशेष्यमाणत्वात् ज्ञानं भक्तिरूपापन्नम् इति विशेष्यते तदुपायः कः तादृश भक्तिरूपापन्नं यत् ज्ञानं तस्य उपायः कः इति चेत् आगमजन्यं ज्ञानं विवेकादि साधनसप्तक अनुगृहीतं ज्ञानं तमेतं वेदानवचनेन ब्राह्मणाः विविदिषन्ति यज्ञेन दानेन तपसा अनाशकेन इति तत्र पश्यन्तु ब्राह्मणाः विविदिषन्ति इति गृहस्थाश्रमविषये इदम् उक्तमस्ति परन्तु सर्वाश्रमेपि इदं भवति तत्तद् आश्रमम् उचित कर्मानुष्ठानेन किं भवति उपासनं निष्पद्यते इति साधनसप्तक अनुगृहीतं ज्ञानम् इति श्रुते आह च भगवान् पराशरः तत्प्राप्तिहेतुर्विज्ञानं तत्प्राप्तिहेतुर्ज्ञानञ्च कर्मचोक्तं महामुने ज्ञानञ्च कर्मचोक्तं महामुने तत्प्राप्तिहेतुः ब्रह्मप्राप्तिहेतुः ज्ञानं भवति कर्म च भवति आगमोत्थं विवेकाच्च द्विधा ज्ञानं तथोच्यते आगमोत्थं ज्ञानम् एकं विवेकाच्च ज्ञानं तत्र उच्यते ज्ञानं द्विधा भवति आगमोत्थ ज्ञानं विवेकादिभिः उत्थं न विवेकादिभिः जायमानं च ज्ञानं भवति तथा च परा इत्यनेन अपरोक्षं ज्ञानम् उक्तम् तेन अपरोक्षज्ञानेन भक्तिरूपापन्नज्ञानेन अक्षरम् अधिगम्यते अक्षरशब्दवाच्यं ब्रह्म प्राप्यते तत्र अपरा ऋग्वेदः इत्यस्ति धर्मशास्त्राणि इति पर्यन्तमस्ति मीमांसा न्याय धर्मशास्त्राणि इति
तत्र सर्वेपि तत्र विद्यास्थानविशेषाः अत्र उक्ताः, परन्तु तत्र विद्यास्थानानि नार्थः, तत्र तज्जन्यं ज्ञानमर्थः। आगमोत्थं ब्रह्म साक्षात्कार हेतुभूतं परोक्षज्ञानम् उक्तम्। आगमादिभिः जायमानं ब्रह्म साक्षात्कार हेतुभूतं परोक्षज्ञानम् उक्तम्। तत्र ब्रह्म साक्षात्कार इत्यनेन ब्रह्म साक्षात्कार हेतुभूतम् इत्यस्ति किल। ब्रह्म साक्षात्कारं प्रति आगमोत्थज्ञानं कथं हेतुः भवति चेत् परम्परया हेतुर्भवति। ब्रह्म साक्षात्कारं प्रति आगमोत्थज्ञानं परम्परया उपासनद्वारा हेतुर्भवति। तत्र ब्रह्म साक्षात्कारं प्रति आगमोत्थज्ञानस्य साक्षात्कारणत्वं तु नास्ति, उपासनद्वारा कारणत्वम् एव वक्तव्यम्। सांगस्य सेतिहास पुराणस्य सधर्मशास्त्रस्य समीमांसस्य वेदस्य ब्रह्मज्ञानोत्पत्ति हेतुत्वात् इत्युक्तम्। ब्रह्मज्ञानोत्पत्ति हेतुत्वात् ब्रह्मज्ञानम् इत्यनेन उपासनम् उच्यते। ब्रह्म उपासनं प्रति सांगस्य सेतिहासपुराणस्य समीमांसस्य वेदस्य हेतुत्वं वर्तते। अतः उपासनं प्रति हेतुत्वात् ब्रह्मसाक्षात्कार हेतुत्वम् उच्यते। यया तदक्षरमधिगम्यते इति उक्तं। तत्र अथ परा यया तदक्षरमधिगम्यते साक्षात् ब्रह्म प्राप्यते। तत्र द्वे विद्ये वेदितव्ये इति ब्रह्म प्रेत्सुना द्वे विद्ये वेदितव्ये इत्युक्तम्। ब्रह्म प्राप्तिं यः इच्छति तेन आगमोत्थज्ञानमपि प्राप्तव्यम् इत्युक्तम्। आगमोत्थज्ञानेन ब्रह्मप्राप्तिर्भवति वा चेत् परम्परया भवति, साक्षात् भवति भक्तिरूपापन्न ज्ञानेन इति स्थितिः। अथ परा यया तदक्षरमधिगम्यते इति उपासनाख्यं ब्रह्म साक्षात्कार लक्षण भक्तिरूपापन्नं ज्ञानम्। अथ परा यया तदक्षरमधिगम्यते इति उपासनाख्यं ब्रह्म साक्षात्कार लक्षण भक्तिरूपापन्नं ज्ञानं गृह्यते। अथ परा यया तदक्षरमधिगम्यते इति उपासनाख्यं ब्रह्म साक्षात्कार लक्षण भक्तिरूपापन्न ज्ञानम् उच्यते। यतदद्रेश्यमग्राह्यम् इत्यादिना परोक्ष अपरोक्ष रूप ज्ञानद्वय विषयस्य ब्रह्मणः स्वरूपम् उच्यते। यया तदक्षरमधिगम्यते इत्यनेन ब्रह्मस्वरूपम् उच्यते। यतदद्रेश्यमग्राह्यम् इत्यनेन ब्रह्मस्वरूपं परोक्षज्ञान विषयो वा अपरोक्षज्ञान विषयो वा ब्रह्म कीदृशम् इति चेत् यतदद्रेश्यमग्राह्यम् अगोत्रवर्णमचक्षुश्रोत्रं तदपाणिपादम् इति उच्यते। तत्र नित्यं विभुं सर्वगतं सुसूक्ष्मम् इत्यस्ति किल। विभुशब्दः वर्तते, सर्वगतः इति शब्दः वर्तते, सुसूक्ष्मम् इति शब्दः वर्तते। एतेषां शब्दानां पर्यायत्वं तत्र नास्ति। विभुत्वं व्यापकत्वं, सर्वगतत्वम् इत्यनेन किम् उक्तं? सर्वत्र विभुत्वं नाम व्यापकत्वं, सर्वगतत्वं नाम सर्वत्र अन्तःप्रवेशवत्वं, सर्वान्तःप्रवेशवत्वं। सूक्ष्मत्वम् इत्यपि अस्ति किल। आकाशवत् अप्रतिगतत्वं सूक्ष्मशब्देन उच्यते। उपनिषत्
उपनिषद्भाष्ये एवं वर्तते अद्रेश्यम् अदृश्यम् ज्ञानेन्द्रिय विषयम् अग्राह्यम् पाण्यादि कार्य हानोपादानाद्य विषयम् अगोत्रम् कुलरहितम् अवर्णम् अपेत ब्रह्मक्षत्रादिकम् रूपरहितम् इति नार्थः अवर्णम् अपेत ब्रह्मक्षत्रादिकम् अचक्षुश्रोत्रम् ज्ञानेन्द्रियरहितम् अपाणिपादम् कर्मेन्द्रियरहितम् नित्यम् काल अपरिच्छिन्नम् विभुम् देश अपरिच्छिन्नम् सर्वगतम् सर्वेषु अन्तः प्रविश्य स्थितम् तत्र हेतुमाह सुसूक्ष्मम् इति तत्र हेतुमाह सुसूक्ष्मम् इति उक्तविशेषण विशिष्टम् यत् तद् अव्ययम् यद्भूतयोनिम् परिपश्यन्ति धीराः इति धीराः प्रज्ञानशालिनः इति योनिशब्दस्य उपादानमर्थः इति भाष्यम् अत्र यत्तदग्रेश्यमग्राह्यम् इति परोक्ष अपरोक्ष ज्ञानद्वय विषयस्य परस्य ब्रह्मणः स्वरूपमुक्तम् अनन्तरम् यथोर्णनाभिसृजते गृह्णते च इत्यादिना यथोक्तस्वरूपात् परस्मात् ब्रह्मण अक्षरात् कृष्णस्य चेतनाचेतनात्मक प्रपञ्चस्य उत्पत्तिः उक्ता तत्र अपरोक्षज्ञानस्य कथं स्वरूपविषये अपरोक्षज्ञाने स्वरूपविषयः न भवति वा स्वरूपविषयेन अपरोक्षज्ञानं शाब्दबोधे स्वरूपविषयः न भवति वा प्रत्यक्षे एव स्वरूपविषयः इति नास्ति किल ज्ञाने विषयः भवितुमर्हति स्वरूपं यथोर्णनाभिसृजते गृह्णते च इत्यनेन परस्मात् अक्षरशब्दवाच्यात् कृष्णस्य जगतः उत्पत्तिः उक्ता विश्वमिति वचनात् न अचेतनमात्रस्य उत्पत्तिः उच्यते विश्वम् इति शब्दः चेतनाचेतन प्रपञ्चपरः तपसा चीयते ब्रह्म ततो न अभिजायते अन्नात् प्राणो मनः सत्यम् लोकात् कर्मसु चामृतम् इति ब्रह्मणः विश्वोत्पत्ति प्रकारः उच्यते तपसा संकल्पेन चीयते ब्रह्म वर्धते ततो न अभिजायते अन्नम् प्रधानम् अव्याकृतम् अभिजायते अन्नात् प्राणः मनः सत्यम् लोकाः कर्मसु च अमृतम् इति तत्र अन्नशब्दितात् अव्याकृतात् प्राणः मुख्य प्राणः अंतःकरणं मनः सत्यं सत्यशब्दस्य सत्यञ्च अर्थञ्च सत्यमभवति इत्यतः सत्यशब्दस्य भोक्तृवर्गः अर्थः लोकाः स्वर्गादयः लोकाः कर्मसु च अमृतम् कर्मसु च अमृतम् इत्यस्य अयमर्थः अमृतत्व साधनं कर्म अथवा कर्मसु इति निर्धारणे सप्तमी कर्म मध्ये मोक्षार्थं यत् कर्म तदपि जायते कर्मसु मध्ये अमृतं मोक्षाख्यं यत् कर्म तदपि तेन जायते इत्यर्थः इतः परं किमुक्तं यस्य ज्ञानमयं तपः इति वक्ष्यमाणत्वात् यस्य ज्ञानमयं तपः इति वक्ष्यमाणत्वात् तपश्शब्दस्य ज्ञानमर्थः इति भाष्ये उक्तम् चीयते उपचीयते बहुस्यामिति संकल्परूपेण ज्ञानेन ब्रह्म सृष्टि उन्मुखं भवति वर्धते इत्यस्य कोऽर्थः सृष्टि उन्मुखं भवति इत्यर्थः ततः अन्नम् अभिजायते अद्यते इति अन्नम् विश्वस्य भोक्तृवर्गस्य भोग्यभूतं भूतसूक्ष्मम् अव्याकृतं परस्मात् ब्रह्मणः जायते इत्यर्थः तदेव उपनिषद्भाष्येऽपि लिखितम् विश्वस्य भोक्तृवर्गस्य
भोग्यभूतं यत् भूतसूक्ष्मम् अव्याकृतं भोक्तृवर्गस्य भोग्यभूतं किं भवति प्रकृतिरेव परन्तु मूलप्रकृतेः भोग्यत्वं नास्ति तथापि तदेव अनन्तरकाले भोग्यं भविष्यति किल अतः भोग्यभूतं भूतसूक्ष्मम् अव्याकृतम् अत्रापि भूतसूक्ष्मशब्दस्य सूक्ष्मभूतम् इत्यर्थः तत्र शरीरस्य चेतनेन साकं देहान्तरप्राप्तिकाले गमनम् उक्तमस्ति तत्र भूतसूक्ष्मेण साकम् अयं पुरुषः देहान्तरप्राप्त्यर्थं गच्छति इत्युक्तम् तत्र भूतसूक्ष्मशब्दः अन्यार्थकः अत्र भूतसूक्ष्मशब्दः सूक्ष्मभूतपरः प्रधानपरः अव्याकृतं परस्मात् ब्रह्मणा जायते इत्यर्थः प्राणमनः प्रभृति च स्वर्गापवर्गरूप फलसाधनभूत कर्मपर्यन्तं सर्वं विकारजातं तस्मादेव जायते यस्सर्वज्ञ सर्ववित् इत्यादिना सृष्ट्युपकरणभूतं सार्वज्ञ सत्यसंकल्पत्वादिकम् उक्तम् यस्सर्वज्ञ सर्ववित् इत्यादिना सृष्टि उपकरणभूतं सार्वज्ञ सत्यसंकल्पत्वादिकम् उक्तम् इति सर्वज्ञात् सत्यसंकल्पात् परस्मात् ब्रह्मणः अक्षरात् कार्याकारं ब्रह्म नामरूप विभक्तं भोक्तृभोग्यरूपं च जायते तस्मादेतद् ब्रह्म नामरूपम् अन्नं च जायते इत्यत्र सर्वज्ञात् सत्यसंकल्पात् परस्मात् ब्रह्मणः अक्षरात् एतत् कार्याकारं ब्रह्म नामरूप विभक्तं भोक्तृभोग्यरूपं च जायते तदेतत् सत्यम् इत्यस्ति कार्याकारं ब्रह्म इति व्याख्यानं कृतं परन्तु अत्र ब्रह्मशब्दः प्रकृतिपरः इत्येव निश्चयः तदेतत् सत्यम् इत्यस्ति तत् ब्रह्मैव नित्यम् उत्पत्ति विनाशादि षड्भाव विकार शून्यम् इत्यर्थः परस्य ब्रह्मणः निरुपाधिक सत्यत्वम् उच्यते षड्भाव विकार शून्यत्वम् उच्यते अनन्तरं मन्त्रेषु कर्माणि कवयो यान्यपश्यन्तानि त्रेतायां बहुधा सन्ततानि तान्याचरत नियतं सत्यकामाः इति श्रुतिः अनन्तरं वर्तते तत्र सार्वज्ञ सत्यसंकल्पत्वादि कल्याणगुणाकरम् अक्षरं पुरुषं स्वतः सत्यं नित्यं कामयमानाः तत्प्राप्तये फलान्तरेभ्यो विरक्ताः ऋग्यजुस्साम अथर्वसु कविभिर्दृष्टानि वर्णाश्रमोचितानि त्रेताग्निषु बहुधा सततानि कर्माणि आचरत इति मन्त्रेषु कर्माणि कवयः यानि अपश्यन् तत्र सार्वज्ञ सत्यसंकल्पत्वादि कल्याणगुणाकरः अक्षरः सः पुरुषः स्वतः सत्यः सः नित्यः अत्र पश्यन्तु नियतं सत्यकामः नित्यं सत्यं कामयमानाः स्वतः सत्यं कामयमानाः ते तु नियतं सत्यकामाः ते किं कुर्युः तानि आचरत कानि आचरत त्रेतायां सम्बद्धानि बहुधा सन्ततानि कर्माणि आचरत त्रेताग्निषु सम्बद्धानि कर्माणि सततं सर्वदा सन्ततानि कर्माणि आचरत इति उच्यते वर्णाश्रम उचितानि कवयः मन्त्रेषु कर्माणि यानि अपश्यन् कविभिर्दृष्टानि मन्त्रेषु दृष्टानि ऋग्यजुस्साम अथर्वसु दृष्टानि ऋग्यजुस्साम अथर्वसु वेदेषु मन्त्रेषु नाम वेदेषु कविभिर्दृष्टानि वर्णाश्रमोचितानि त्रेताग्निषु सम्बद्धानि सर्वदा सततं कुर्वीत इति वदति एष वः पन्थाः सुकृतस्य लोके पुण्यभूते लोके एष वः पन्था इत्यारभ्य एष वः पुण्यः सुकृतो ब्रह्मलोकः एष वः पन्थाः इत्यनेन
पुण्यफलभूते लोके अयमेव मार्गः इत्युक्तम्। एष वः पुण्यसुकृतो ब्रह्मलोकः। अनन्तरं बहवः उक्तः वर्तन्ते। एष वः पुण्यः सुकृतो ब्रह्मलोकः। एषः वः पुण्यः सुकृतः ब्रह्मलोकः। एषः वः सुकृतः ब्रह्मलोकः इति। वः भवतां पुण्यः सुकृतसाध्यः ब्रह्मलोकः एषः एव भवति इति। अत्र ब्रह्मलोकशब्दस्य चतुर्मुखलोकः इत्यर्थः। चतुर्मुखलोकपर्यन्तम् अत्र उच्यते। पुण्यः पुण्यसाध्यः सुकृतः यः ब्रह्मलोकपर्यन्तं फलम् इति एतावत्पर्यन्तम् उक्त्वा तत्र कर्मानुष्ठानप्रकारं तत्र बहु मध्ये उक्तमस्ति। कर्मानुष्ठानप्रकारं श्रुतिस्मृतिचोदितेषु कर्मसु एकतरकर्मवैधुर्येऽपि इतरेषाम् अनुष्ठितानामपि निष्फलत्वम्। तत्र एकतरकर्मवैधुर्येऽपि एकतरकर्म अन्यतरस्य कर्मणः अभावे इतरकर्मणः अनुष्ठानेऽपि निष्फलत्वमेव भवति। अयथा अनुष्ठितं तावत् अननुष्ठितसमानम् एवम् उक्त्वा अयथा अनुष्ठितं चेत् अननुष्ठितसमानम्। तत्र एतेषु कर्मसु अन्यत एकस्य लोपे सति निष्फलत्वमेव इति एतत् सर्वम् उक्त्वा प्रवाक्येते अदृढा यज्ञरूपाः अष्टादशोक्तम् अवरम्येषु कर्म इति। तत्र अष्टादशोक्तम् अवरम्येषु कर्म। अष्टादश स्मृतिषु उक्तम् श्रुतेरपि प्रदर्शनार्थम्। अष्टादश स्मृतयः सन्ति किल। अष्टादश स्मृत्युक्तम् श्रुतिस्मृतिचोदितम् इत्यर्थः। इदं कर्म अवरम्। एते यज्ञरूपाः अदृढाः प्लवाः। षोडश ऋत्विक् पत्नी यजमानरूप अष्टादश कर्तृ आश्रितत्वेन अवरफलाभिसन्धि मत्तया अश्रेष्ठं कर्म येषु यजमानेषु वर्तते ते यज्ञप्रधानाः पुरुषाः जीर्णनौकाः इव भवन्ति इत्यर्थः इति उपनिषद्भाष्यम्। अयमपि अर्थः श्रुतप्रकाशिकायाम् उक्तः। अष्टादशोक्तम् इत्यस्य अन्योऽपि अर्थः उक्तः अस्माभिः पूर्वमेव। अष्टादश स्मृत्युक्तम् स्मार्तं कर्म। तत्र स्मृतिशब्देन श्रुतिरपि उपलक्ष्यते। श्रुतिस्मृतिचोदितं कर्म येषु यजमानेषु वर्तते ते यजमानाः प्लवाः जीर्णनौकाः इव भवन्ति इत्यर्थः। तदनन्तरं कुतः इति चेत् फलाभिसन्धिपूर्वकत्वेन एतत् श्रेयः येऽभिनन्दन्ति मूढाः जरामृत्यु ते पुनरेवापि यन्ति। एतत् श्रेयः ये अभिनन्दन्ति मूढाः ते जरामृत्यु ते पुनरेवापि यन्ति। ते जरामृत्युञ्च पुनः पुनः प्राप्नुवन्ति। फलाभिसन्धिपूर्वकत्वेन ज्ञानविधुरत्वेन अवरं कर्म ये आचरन्ति तेषां पुनरावृत्तिः भवति इत्युक्त्वा तपश्रद्धे ये ह्युपवसन्ति इति अनन्तरम् उक्तम्। तपश्रद्धे ये हि उपवसन्ति अरण्ये शान्ताः विद्वांसः भैक्षचर्यां चरन्ति इत्युक्तम्। ये फलसम्बन्धिरहितं ज्ञानिना अनुष्ठितं कर्म तावत् प्रशस्तं वर्तते। ते किं कुर्वन्ति सूर्यद्वारेण ते विरजा प्रयान्ति
यत्र अमृतः स पुरुषो हि अव्ययात्मा इत्येषां वैकुंठ प्राप्तिः भवति तुच्यते। तत्र फलापि संधिरहिततया कर्मानुष्ठानं ये कुर्वन्ति ते मोक्षं प्राप्नुवन्ति इति तस्य प्रशंसां कृत्वा परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्त्यकृतकृतेन तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् समित्वाणि श्रोत्रियं ब्रह्मनिष्ठम् तस्मै विद्वानुपसन्नाय सम्यक् प्रशान्तचित्ताय शमान्विताय येनाक्षरं पुरुषं वेद सत्यं प्रोवाच तां तत्त्वतो ब्रह्मविद्याम्। अस्य श्लोकद्वयस्य अर्थवर्णनं पूर्वमेव कृतं जिज्ञासाधिकरणे। प्रोवाच इत्यस्य प्रब्रूयाद् इत्यर्थः उक्तः वर्तते। इत्यादिना केवलकर्मफलेषु विरक्तस्य यथोदितकर्मानुगृहीतं ब्रह्मप्राप्तिपायभूतं ज्ञानं जिज्ञासमानस्य आचार्य उपसदनं विधाय अयं नियमविधिः आचार्य उपसक्तिः विहिता वर्तते। तदनन्तरं तदेतत् सत्यम् इति द्वितीयमुण्डके सुदीप्तादित्यादिना स्वविद्याग्रन्थिं विक्रेतैव सौम्य इत्यन्तेन तत्र तदेतत् सत्यम् इत्यारभ्य बहवः विषयाः उक्ताः। सः अविद्याग्रन्थिं विकरति सौम्य इत्यन्तेन अक्षरस्य भूतयवने परस्मात् ब्रह्मणः तत्र पूर्वं भूतयोनिः अक्षरशब्दवाच्यः परमात्मा उक्तः। तत्र केचित् गुणाः अनुक्ताः ते गुणाः अत्र उक्ताः। अत्र के गुणाः उक्ताः इति दिव्योऽख्यमूर्तः पुरुषः इत्यादिना तस्य केचित् गुणाः उक्ताः। अप्राणो ह्यमनः शुभ्रः इति केचित् गुणाः उक्ताः। तस्य अग्निर्मूर्धा चक्षुषी चन्द्रसूर्यौ इत्यनेन तस्य विश्वरूपत्वम् उक्तम्। एतत् सर्वम् अत्रे वदति। पूर्वम् अनुक्ताः केचित् स्वरूपगुणाः उक्ताः। के ते स्वरूपगुणाः? सर्वभूतान्तरात्मत्वं, विश्वशरीरत्वेन विश्वरूपत्वं, तस्माद् विश्वसृष्टिः। एतस्माद् जायते प्राणा मनः सर्वेन्द्रियाणि च कं वायुर्ज्योतिः आपः पृथिवी विश्वस्य धारिणी इत्यादिना तस्मात् विश्वसृष्टिः उक्ता। एतत् सर्वम् उक्त्वा आविसन्निहितम् इति आविसन्निहितम् इत्यनेन द्वितीयमुण्डके एव योगिनाम् अपरोक्षं सन्निहितम् इत्युक्तम्। तस्यैव अक्षरस्य अव्याकृतात् परतोऽपि पुरुषात् परभूतस्य ब्रह्मणः परमव्योमनि प्रतिष्ठितस्य अनवधिकाशे आनन्दरूपस्य हृदयगुहायाम् उपासनप्रकारः उक्तः। आविसन्निहितम् योगिनां सह सन्निहितः वर्तते। कथं सन्निहितः? हृदयगुहायां संस्थाप्यते, उपासते। सः परमपुरुषः अव्याकृतात् परः पुरुषः, तस्मादपि परभूतः। सः परव्योमिनि प्रतिष्ठितः, श्रीवैकुण्ठे प्रतिष्ठितः, अनवधिकार्षे आनन्दस्वरूपः। हृदयगुहायां तस्य कथम् उपासनं कर्तव्यम् इति एतद्यो वेद निहितं गुहायाम् इति हृदयगुहायां तस्य उपासनं कथं कर्तव्यम् इत्युक्त्वा उपासनं तावत् परभक्तिरूपम् इत्यपि अत्रैव उक्तमस्ति। उपासनं परभक्तिरूपम्, उपासनस्य अविद्या विमोकपूर्वं ब्रह्मसमं ब्रह्मानुभवफलं च उपदिश्य उपसंहृतम्। ब्रह्मवेद ब्रह्मैव भवति इति वाक्यम् अत्र वर्तते। तत्र ब्रह्मसमं ब्रह्मानुभवम् इत्यस्ति किल, तद् इदं वाक्यं प्रसिद्धम्। निरञ्जनः परमं साम्योपैति इति वाक्यम् अत्र अस्ति। निरञ्जनः परमं साम्योपैति इति वाक्येन
अत्र पश्यन्तु उपासनं परभक्तिरूपमिति कुत्र उक्तम् इति चेत् यमैवेष वृणुते तेन लभ्यः तस्य एष आत्मा वृणुते तनुं स्वाम् इति वाक्यम् अत्र स्मारितम्। तथा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्योपैति इत्यनेन परमसाम्यापत्तिरूपमोक्षः उक्तः एवमुपसंहारः कृतः। अतः अत्र पश्यतु आरम्भे एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा कृता, अन्ते तावत् मोक्षस्वरूपम् उक्तम्। एवम् इदं प्रकरणं प्रकृतेः चेतनाच्च पुरुषं विशिनट्टि भेदव्यपदेशोऽपि वर्तते। अस्मिन् प्रकरणे प्रधानपुरुषौ न प्रतिपाद्येते इति वर्तते। भेदव्यपदेशः अत्र वर्तते। दिव्यो ह्यमूर्तः पुरुषः स बाह्याभ्यन्तरो ह्यजः अप्राणो ह्यमनः शुभ्रः अक्षरः परतः परः इति। दिव्यः हि अमूर्तः पुरुषः सः बाह्याभ्यन्तरः हि अजः सर्वत्र व्यापकः वर्तते। अप्राणः हि अमनः शुभ्रः इति। एतैः गुणैः तत्र अक्षरात् अव्याकृतात् परः यः समष्टिरूपः समष्टिपुरुषः तस्मादपि परभूतः यः अदृश्यत्वादिगुणः सः अदृश्यत्वादिगुणकः अक्षरशब्दाभिहितः परमात्मा इत्यर्थः इति लब्धम्। तर्हि दिव्यो ह्यमूर्तः पुरुषः इति श्रुतिः दिव्यो ह्यमूर्तः पुरुषः इति श्रुतिः स्पष्टं तत्र भेदं प्रतिपादयति। तत्र बाह्यांतर सर्ववस्तु आत्मत्वं तत्र उक्तम्। अप्राणः हि अमनाः शुभ्रः इत्यनेन तस्य प्राकृत प्राणादि रहितत्वम् उक्तमस्ति। दिव्यो हि अमूर्तः इत्यनेन द्युसम्बन्धित्वेन तद् अपाणिपादम् इति वा नित्यं विभुम् इति वा अमूर्तत्वेन तेनेदं पूर्णं पुरुषेण सर्वमिति इति भाष्यं वर्तते। दिव्यः इति शब्दस्य अप्राकृतः इत्यर्थः। अप्राकृतत्वं तस्य कथम्? अप्राकृतदिव्यमङ्गलविशिष्टः इत्यर्थः। तादृशत्वं तु चेतने अचेतने च न सम्भवति इति तस्य अर्थः। अक्षरमिति शब्दः कथं प्रवर्तते परमात्मनि चेत् अश्नुते इति अक्षरम् न क्षरति इति वा अक्षरम्। अव्याकृतेऽपि स्वविकारव्याप्त्या भवति। अव्याकृतेऽपि अश्नुते नाम व्याप्नोति इत्यर्थः। अश्नुते इत्यस्य अवयव अत्र अश्नुते इत्यस्य अवयवार्थः तत्र अव्याकृते प्रधानेऽपि सम्भवति। अशुव्याप्तौ इति धातुः। अशुव्याप्तौ इति धातुः स्वविकारव्याप्त्या महदादिवत् नामान्तर अभिलापयोग्य क्षरण अभावात् न क्षरति इति अंशोऽपि न क्षरति इति व्युत्पत्तिरपि प्रकृतो भवति। स्वविकारव्याप्त्या अश्नुते इति व्युत्पत्तिः सम्भवति। न क्षरति इति व्युत्पत्तिः महदादिवत् नामान्तर अभिलापयोग्य क्षरणं प्रकृतेः मूलभूतायाः नास्ति इति कथञ्चित् अक्षरत्वं प्रकृतेरपि सम्भवति। रूपोपन्यासाच्च इति अन्तिमं सूत्रम्। अग्निर्मूर्धा चक्षुषीतं सूर्यौ दिशश्रोत्रे वाग्विवृताश्च वेदाः वायुप्राणो हृदयं विश्वमस्य तद्भ्यां पृथिवी ह्येष सर्वभूतान्तरात्मा इति सर्वभूतान्तरात्मनः परमात्मनः एव इदं रूपं सम्भवति। अग्निर्मूर्धा अग्निशब्दस्य द्युलोकः इत्यर्थः। द्युलोकः मूर्धा भवति।
चंद्रसूर्यौ चक्षुषी भवतः दिशः श्रोत्रे भवन्ति। वाग्विवृताश्च वेदाः इत्यस्ति। वाग्विवृताः वाक् नाम का इति चेत् वाग्विवृताः इत्यस्य वागिन्द्रियव्यापाराय वेदाः। वाग्विवृता समस्तपदम्। वागिन्द्रियव्यापाराय वेदाः। वायुः महावायुरेव प्राणः भवति। भगवतः शरीरम् इति चेत् तत्र प्राणः अपेक्षितः किल। वायुरेव देहधारकप्राणः। अनन्तरं किम् अस्ति? हृदयं विश्वम् जगत्सर्वमस्य हृदयाख्यं मांसविशेषः। जगत्सर्वम् अस्य हृदयाख्यं जगत्सर्वं तस्य हृदयं भवति। हृदयाख्य मांसविशेषः भवति। पद्भ्यां पृथिवी इत्र पादावेव पृथिवी इत्यर्थः। प्रकृत्यादिभ्यः उपसंख्यानम् इति सूत्रेण तत्र तृतीया भवति। पादोपलक्षिता पृथिवी इत्यर्थः। पादोपलक्षिता इति मास्तु, पद्भ्यां पादाभिन्ना पृथिवी इत्यर्थः। ईदृशं रूपं तावत् चेतनाचेतनयोः न सम्भवति इति कृत्वा रूपोपन्यासाच्च अदृश्यत्वादिगुणकः परमात्मैव